अस्तु महोदयः। अस्तु सर्वेभ्यः नमस्कारः नमो नमः भवतां सर्वेषामपि हार्दं हार्दं स्वागतमस्ति अस्यां कक्षायां। तर्हि यावत् वयं पठितवन्तः ततः अग्रे चलामः। ततः पूर्वं सरस्वतीवन्दनां कुर्मः अथवा गणेशवन्दना। गणेशवन्दना नास्ति वा? अस्तु अहमेव करोमि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। तर्हि गतदिवसे वयं यावत् पठितवन्तः, पिछले दिन हम लोग जहाँ तक पढ़े थे वहाँ से आगे चलेंगे न। गतदिवसे अजन्ति इकारान्त स्त्रीलिङ्गशब्दानां वाचनं भवति स्म। इदानीम् इकारान्तशब्दानां वाक्यप्रयोगः कथं भवति तद्वयं पश्यामः। तर्हि इकारान्तशब्दानां वाक्यप्रयोगः यथा भारतम् अस्माकं जन्मभूमिः अथवा भारतभूमिः अस्माकं जन्मभूमिः अस्ति। एवमपि वाक्यं कर्तुं शक्नुमः। तर्हि एकः एकः वाक्यं सर्वेपि एकमेकं वाक्यं वदन्तु। अमित जोशी महोदय, एस् लक्ष्मी महोदय वदतु भवती एव। एषा बुद्धस्य मूर्तिः। एषा बुद्धस्य मूर्तिः। आं शोभनम्। अन्यः? अमित जोशी महोदय। 12 जनवरी मासे रामचन्द्रस्य मूर्तिः प्रतिष्ठा भविष्यति। आम्, मूर्तेः प्रतिष्ठा भविष्यति। मूर्तेः तत्र न। अस्तु, स्वबलम्। नीतू महोदय। नीतू महोदय ध्वनि गच्छति? अर्चना महोदय। जी। वाक्यं गंगा अस्माकं देशे वहति। गंगा नदी अस्माकं देशे वहति। गंगा नदी अस्माकं देशे प्रवहति। वहति स्थाने प्रवहति करोति चेत् प्रवहति। नाम शब्दः तु तथैव, किन्तु विशिष्टरूपेण प्रवहति इति भवति तदा इतोपि सम्यक् समीचीनं भवति। अस्तु, अग्रे वदिष्यति नीतू महोदय।
नीतू महोदया। अग्रे अस्ति नाम रञ्जना महोदये। आं महोदय। दीपस्य दीप्तिः प्रकाशति। हम्म? दीपस्य दीप्तिः प्रकाशति। दीप्तिः प्रकाशति। आं महोदय। प्रकाशति इत्यस्मिन् विषये दीपस्य दीपिः इति सम्यक् नास्ति न। दीप्ति दीप्तिः भवति। दीपस्य दीप्तिः भवति न? शोभनं। धनराज महोदय। मम भगिन्याः नाम प्रीतिः अस्ति। प्रीतिः अस्ति। शोभनम्। उत्तमं वाक्यम्। आशीष महोदय। आशीष महोदय। प्रवीण महोदय। प्रधानमंत्री महोदयस्य कीर्तिः विश्वे प्रसरति। आम्, शोभनम्। उत्तमं। समीचीनं वाक्यम्। अन्तिमे नीरज महोदय। हाँ जी सर। सर इसके लिए माफी, अभी थोड़ा समझ में नहीं आया, अभी ज्वाइन किया मैंने। त्र नाम यत् इकारांत शब्दानां वाक्य प्रयोगः। इकारांत शब्दों का वाक्य प्रयोग न अवगच्छति चेत् ये एतानि वाक्यानि सन्ति तस्मिन् कमपि एकं वाक्यं स्वीकृत्य वदतु। जी जी, जैसे भारतम अस्माकं जन्मभूमि। जन्मभूमिः अस्ति अथवा भारतदेशः अस्माकं जन्मभूमिः वर्तते। अस्तु, शोभनम्। इकारान्त शब्दानां वाक्यप्रयोगः अभवत्। अब ईकारान्त स्त्रीलिंग शब्दानां यथा नदी, देवी, राजधानी, पुत्री, पत्नी, वाणी, नगरी, जननी, शालिनी, मालिनी, दूरवाणी, नलिनी, सावित्री इत्यादयः। तत्र एकवचनं, द्विवचनं, बहुवचनं न एवं भवति। निमेष अहं स्वीकरोमि किञ्चित्। भवतु अभवत्। यथा अत्र पश्यन्तु, नदी नद्यौ नद्यः, देवी देव्यौ देव्यः, राजधानी राजधान्यौ राजधान्यः, पुत्री पुत्र्यौ पुत्र्यः, पत्नी पत्न्यौ पत्न्यः, वाणी वाण्यौ वाण्यः, दूरवाणी दूरवाण्यौ दूरवाण्यः, नगरी नगर्यौ नगर्यः, जननी जनन्यौ जनन्यः। उकारान्त स्त्रीलिंग शब्द एतेषां तर्हि वाक्यप्रयोगं कुर्मः। यथा भारतदेशे प्रसिद्धा नदी गंगा अस्ति। भारतस्य राजधानी दिल्ली अस्ति, नई दिल्ली अस्ति अथवा नवदेहली अस्ति न। एवमेव वाक्यप्रयोगं कृत्वा वदन्तु। कः वक्तुमिच्छति? अमित महोदय। राजकोट नगर आजी आजी नदी राजकोट नगरे आजी नदी अस्ति न। अस्ति। शोभनं। रञ्जना महोदय। वाराणसी भारतस्य सांस्कृतिक नगरी अस्ति। शोभनम्। उत्तमम्। अग्रे वदिष्यति एस् लक्ष्मी महोदय।
हम्म, अहं देवीं पूजयामि। देवीं पूजयामि। अत्र मूलरूपेण तु प्रथमा विभक्तौ भवति परिवर्तनं तदा एव वरं प्रातिपदिके भवतु। देवी देवीं पूजयामि वाक्यम् अशुद्धं नास्ति, तथापि वयं पूर्वं प्रातिपदिकं रूपेण तत्र प्रथमा विभक्तौ परिवर्तनं कुर्मः, तदनन्तरं द्वितीया तृतीया अन्यत्र गच्छामः। हाँ, अर्चना महोदय। महाराज दशरथ पत्न्या सह विराजति। महाराजः दशरथः पत्न्या सह, तत्र पत्न्या किमर्थं भविष्यति? पत्न्याः न पत्नीभिः, तस्य तु तिस्रः पत्न्यः आसन् न? हम्म, पत्नीभिः सह विराजते। चलतु। उकारान्त स्त्रीलिंग शब्दाः यथा तनुः रज्जुः रेणुः, मन्ये अग्रे सम्भवतः वाक्यानि आगमिष्यन्ति, किन्तु ततः पूर्वं तनुः रज्जुः रेणुः चञ्चुः चमूः, उकारान्त ऊकारान्त, वधूः भ्रूः भूः श्वश्रूः न इत्यादयः ते उकारान्त स्त्रीलिंग शब्दाः सन्ति। तर्हि एवं यथा भवत्याः श्वश्रूः का अस्ति, श्वश्रूः का अस्ति, चमूः इत्युक्ते सेना न, तनुः कृशा अथवा लघु लघु विषये तनुः इति भवति तत्र। तर्हि एतेषाम् अग्रे चलतु, वाक्यानि आगमिष्यन्ति, तथानुगुणं वयं कथं परिवर्तनं भवति एकवचने द्विवचने बहुवचने इति पश्यामः। यथा तनुः तनू तनवः, अग्रे एवमेव वदतु यशलक्ष्मी महोदय अग्रिमम्। किं वदन्? रज्जुः इत्यस्य परिवर्तनं कृत्वा त्रिषु वचनेषु, त्रिषु वचनेषु हाँ, चो किम् अस्ति? चञ्चुः भवति चोञ्च, चोच्। पक्षिणः भवन्ति खलु, तेषां मुखं। पक्षिः चञ्चेन चञ्चुना चञ्चुना, तत्र किञ्चित् भिन्नं रूपं चलति न, एतदर्थमेव वदामि प्रथमा विभक्तौ कुर्वन्ति चेत् समस्या न भवति। पक्षिणः चञ्चुः तीक्ष्णः भवति, तीक्ष्णा भवति, पक्षिणः चञ्चुः तीक्ष्णा भवति न, एवं प्रकारेण किमपि वाक्यम् अहं वदामि केवलम् एकवचने द्विवचने बहुवचने, यथा चञ्चुः चञ्चू चञ्चवः। अच्छा, अस्तु, चमूः चम्वौ चम्वः। आम्, वदतु, वदति चेत् एकं समापयतु। ब्रुवौ ब्रुवः। अमित जोशी महोदय। भूः भूवौ भूवः। रंजना महोदय। श्वश्रुः श्वश्रौ श्वश्रु श्वश्रुवः। धनराज महोदय। श्वश्रूः एव वदतु भवान्। एतस्याः उच्चारणं किञ्चित् समीचीनं नासीत्, अतः भवान् एतस्य पुनः उच्चारणं कारयतु। श्वश्रुः
श्वश्रोः श्वश्रुः श्वश्रुवः स्वश्रुः स्वस्रौ स्वश्रुवः न अस्तु अग्रे वदिष्यति प्रवीण महोदय प्रवीण महोदय वधूः वध्वौ वध्वः वधूः वध्वौ वध्वः शोभनम् ह्रस्वदीर्घ गुरुजी उकारान्तयोः वदतु महोदय गुरुजी एक भ्रू भ्रूः और भूः इसका अर्थ क्या है? भ्रूः इत्युक्ते तत्र भौः न भाव ब्रो ब्रो न भाव हाँ भूः हाँ भूमिः भू इत्युक्ते भूमिः धरा पृथिवी भूमि ठीक ह्रस्वदीर्घ उकारान्तयोः वाक्यप्रयोगः इदानीं वाक्यम् आगच्छति तर्हि एकमेकं वाक्यं वदन्तु वदिष्यति इदानीं अर्चना महोदय एषा रज्जुः दीर्घा एषा रज्जुः अत्र पश्यन्तु दीर्घा एषा कथम् अभवत् केवलं मुख्यकारणम् अस्ति रज्जुः रज्जुः अस्ति स्त्रीलिङ्गे अतः एषा दीर्घा रज्जुः एवमपि कर्तुं शक्नुमः तर्हि इत्युक्ते नाम विशेषणम् अस्ति सर्वनाम विशेषणं रज्जुः इत्यस्य एषा तथा च दीर्घगुण इत्यादि दिकं गुणवाचकं कुर्मः चेत् दीर्घा दीर्घा रज्जुः न अग्रे द्वितीयं वाक्यं वदिष्यति एस् लक्ष्मी महोदय तनुः स्थूला अस्ति तनुः स्थूला अस्ति शोभनम् रञ्जना महोदय वाक्यं वदतु धनराज महोदय रेणुः आकाशे प्रसरति रेणुः आकाशे प्रसरति अमित महोदय कृष्णस्य वेणुः नाद शृणोति शृणामि वेणुनादं शृणोमि वेणुनादः भवति न नादः तर्हि तत्र द्वितीया विभक्तौ वेणुनादं किन्तु अत्र अस्ति ह्रस्वदीर्घ उकारान्तयोः वाक्यप्रयोगः तर्हि तथा नवीनं वाक्यं तथा न निर्मातुं शक्नोति चेत् यदस्ति एतस्य एव अभ्यासं करोतु घृतस्य चञ्चुः तीक्ष्णा हाँ तत्र यदि द्विवचने कुर्मः धेनुः चरति इत्यस्य द्विवचनं कः वदिष्यति धेनु चरतः धेनुः चरतः अस्तु अर्चना महोदय तस्य बहुवचनं वदतु अर्चना महोदय धेनवः चरन्ति धेनवः चरन्ति आम् धेनुः धेनु धेनवः आम् शोभनं गृहे वधूः शोभते एतस्य बहुवचनं वदिष्यति धनराज महोदय किसका महोदय षष्ठः यद् षष्ठतमं वाक्यमस्ति गृहे वधूः शोभते इसका बहुवचन में
गृहे वधूः शोभते। अन्यः कः वक्तुं शक्नोति? प्रवीण जोशी महोदय, प्रवीण महोदय। प्रवीण त्रिवेदी महोदय, रंजना सिंह महोदय वदतु। रंजना सिंह। गृहे शोभन्तु। गृहे वधवः शोभन्ते। आम्, शोभनम्, उत्तमम्। अग्रे अस्ति, चलतु, एवमेव वाक्यानि सन्ति। अब इदानीम् अग्रे चलामः। ऋकारान्त रूपाणि कथं चलन्ति न? यथा यात्री, धात्री, मात्री, स्वश्री, ननान्द्री, दुहित्री, कर्तृ इत्यादयः तु पुल्लिङ्गे भवन्ति। अत्र मातृत्यस्य माता, मातृ, अत्र एकवारं ध्यानम् एवं ददतु भवन्तः यत् माता मातरौ मातरः तथैव दुहिता दुहितरौ दुहितरः। अन्यत्र सर्वत्र प्रायशः यथा याता यातारौ यातारः, स्वसा स्वसारौ स्वसारः, ननान्दा ननान्दारौ ननान्दारः। परिवर्तनं कुत्र? मातरौ दुहितरौ। समानमेव अन्यत्र सर्वत्रापि प्रायशः आकारान्तयुक्तः अस्ति अन्तेन। तदनन्तरं द्विवचनस्य बोधकम् अस्ति रौ, यतोहि ऋकारान्तः तु मातरौ दुहितरौ मध्ये अरौ इति जानन्तु। अन्यत्र सर्वत्र आरौ इति आदेशः भवति न? अतः माता मातरौ मातरः, दुहिता दुहितरौ दुहितरः। अन्यत्र याता यातारौ यातारः, स्वसा स्वसारौ स्वसारः, ननान्दा ननान्दारौ ननान्दारः। एवं तत्र न कुर्वन्तु यत् ननान्दरौ स्वसरौ यातरौ, यथा माता मातृदुहित्री शब्दः अस्ति न? एतदर्थमहं वदामि। तो वाक्यप्रयोगम् अत्र ईकारान्तस्य मन्ये तत्र एवं न आसीत्, अतः अत्र आगतमस्ति नदी नद्यौ नद्यः, पार्वती पार्वत्यौ पार्वत्यः। तर्हि एकमेकं वाक्यं वदन्तु भवन्तः। यथा उत्तरप्रदेशस्य प्रयागराजे यमुना नदी प्रवहति, यमुना नदी प्रवहति, नदी प्रवहति। अथवा प्रयागराजस्य संगमस्थले नद्यः सन्ति, यतोहि तत्र गंगा यमुना तथा च सरस्वती तु अधुना नास्ति, किन्तु पूर्वम् आसीत्। तर्हि एवं वाक्यं भवितुं शक्नोति न? सूची। तर्हि विश्वविद्यालये विभिन्नप्रकारिकाः सूच्यः भवन्ति। देवी पूजास्थले या मन्दिरे देव्यः भवन्ति। एवं प्रकारेण एकमेकं वाक्यम् आवश्यकं नास्ति बहुवचने एव भवेत्, एकवचने द्विवचने बहुवचने यथा इच्छा भवताम्। नीलाक्षी जी, भवती वाक्यं वदतु एकम्। ओम महोदय। गंगा नदी अस्ति, गंगा यमुने नद्यौ स्तः, गंगा यमुना सरस्वती च नद्यः सन्ति। शोभनम्, उत्तमम्। रंजना महोदय। कादम्बरी रोचकं कथा अस्ति। किं? रोचकं कथा रुचिकरा कादम्बरी रुचिकरा कथा अस्ति। आम्, शोभनम्, उत्तमं वाक्यम्।
अर्चना महोदय। ईश्वरः त्रिलोकी अस्ति। ईश्वरः त्रिलोकी अस्ति। अस्तु। अत्र ईकारान्त स्त्रीलिङ्गशब्दानां वाक्यप्रयोगः अपि अस्ति न? तर्हि एकमेकं शीघ्रं शीघ्रं नीरज महोदय। जी सर। सर ये हो जाएगा वयम देव्यो पूजयन्ते। अगर ये कहे कि हम देवियों को पूजते हैं। हाँ, तर्हि पूज्यन्ते कथं भविष्यति? वयं वदति खलु। हाँ जी। तर्हि वयम् हाँ जी। इत्यनेन सह किं भविष्यति अन्ते? उत्तमपुरुषस्य बहुवचनम्। भवती वदति प्रथमपुरुष बहुवचनं। तो कैसे बोलेंगे सर इसको? हम देवी की पूजा करते हैं। कः वक्तुं शक्नोति एतस्य वाक्यस्य शुद्धरूपम्? हाँ, जैसे एक वचन में हो जाएगा कि मैं देवी की पूजा करती हूँ। हाँ, तर्हि एकवचनस्य वदतु भवती। अन्ये परिवर्ते वदिष्यन्ति। एकवचने ठीक कथं है। वदिष्यन्ति? जी जी हाँ। अहम देवी पूजते। न देवी पूजामि। कः वदिष्यति शुद्धं रूपम्? अहं तु वक्तुं शक्नोमि, किन्तु भवन् रञ्जना महोदय। वयं देव्यौ पूजावः। न, इदानीमपि किञ्चित् दोषः अस्ति। अमित जोशी महोदय। वयं देव्यो पूजामः। अर्चना महोदय। वयं देव्यौ पूजयामः। आम्, तत्र पूजयामः भवति। पूजयामि, पूजयावौ, पूजयामः। द्वितीयं यथा भवती उक्तवती आसीत्, अहं देवी पूजामि न, एवं किमपि उक्तवती। तर्हि देवीं तत्रापि द्वितीया विभक्तिः भविष्यति। अथवा तत्र द्वितीया विभक्तेः प्रयोगं कर्तुं न इच्छति चेत् तत्र षष्ठी विभक्तेः प्रयोगं करोतु। यथा अहं देव्याः पूजनं, किन्तु द्वितीयस्थाने ल्युट् प्रत्ययस्य प्रयोगः भविष्यति न? हाँ। पूजनम्, अहं देव्याः पूजनं करोमि। पूजनं करोमि। जी सर। देवी देव्याः। वयं देवीं पूजयामः अथवा वयं देव्याः पूजनं कुर्मः। अत्र वाक्यानि दत्तानि सन्ति। प्रवीण महोदय। प्रवीण महोदय। ब्रह्मपाल महोदय। दीप महोदय। न जाने मम ध्वनिः एव न गच्छति अथवा भवन्तः उत्तरन्ति एव न। हाँ महोदय। वदन्तु वाक्यं। गौरी दुग्धं ददाति। गौरी दुग्धं ददाति। शोभनम्, उत्तमं वाक्यम्। अत्र यत् किमपि वाक्यमस्ति तदपि पठन्ति, तथापि वरं सुशील महोदय, नाम यदा पर्यन्तं भवन्तः उच्चारणं न करिष्यन्ति, न उच्चारयिष्यन्ति, तावत्पर्यन्तं भाषा न आगमिष्यति। भाषा आगच्छेत् तदर्थं प्रयासः करणीयः। कीदृशः प्रयासः? शुद्धं वा अशुद्धं वा किमपि भवतु, किन्तु प्रयासः भवेत् वक्तुं। सुशील महोदय। अस्तु। अन्तिमरूपेण नीरज महोदय भवती वदतु, अनन्तरम् अग्रे चलामः। जी हाँ। जी सर। सर दूसरा कोई बनाए अपने आप से? हाँ, नवीनं वदति चेत् इतोपि वरं। सोने पे सुहागा अस्ति न? जी। तो सर जैसे ये हो जाएगा, अब मैं हिंदी में बता रही हूँ। गार्गी, इंदिरा गांधी, किरण बेदी महान महिलाएं थी। तो ये होगा गार्गी, किरण बेदी, इंदिरा गांधी महान महिलाएं
महिला से नारी का तृतीय बहुवचन हो जाएगा सर। महिला है ना? वदति चेत् महिला इत्यस्य बहुवचनम्। हम नारी लगाएंगे क्योंकि हम इकारांत में पढ़ रहे हैं। हाँ, तो नारी इत्यस्य नारी नार्यौ नार्यः। नार्यः महानम नार्यः तत्र महान् इति न भवति, महती इति संस्कृत महती। स्त्रीलिंगे भवति। हाँ जी जी सर, महती नार्यः आसीत्। न, तत्र किञ्चित् परिवर्तनम् अस्ति। तत्र नार्यः नाम स्थाने तत्र माति इति स्थाने भवती एवं वदतु यत् महत्यः, महती महत्यौ महत्यः, महत्यः नार्यः सन्ति न, महत्यः नार्यः अथवा महती नार्यः आसीत् लगेगा सर फिर बाद में। न, सन्ति। सन्ति, हाँ। आसीत् स्थाने यदि भूतकाले प्रयोगं कर्तुम् इच्छति चेत् आसन्, महत्यः नार्यः आसन्, अथवा यदि समस्तपदं वक्तुम् इच्छति चेत् महती नार्यः आसन्। महती नार्यः, जी सर, ये सब जी सर, ठीक। हाँ, तो अवगमनम् अभवत् न, महती नार्यः आसन् एवं प्रकारेण महती नार्यः अथवा इंदिरा गांधी महती नार्यः आसन्, महत्यः नार्यः आसन्, महती नार्यः अथवा समस्तपदमपि वक्तुं शक्नोति। द्वितीयं तत्र नाम तथा परिवर्तनं कृत्वापि वक्तुं शक्नोति, यथा भवत्याः इच्छा। अग्रे चलामः। हाँ, ऋकारान्त स्त्रीलिंग शब्दाः यथा माता याता दुहिता ननन्दा स्वसा। अत्र वाक्यमस्ति यथा देवकी कृष्णस्य माता अस्ति न, तर्हि एवमेव उर्मिला सीतायाः याता। याता इति जानन्ति, ज्ञातवन्तः कः आसीत् न, का भवति? नहीं जानते। देवरानी। याता इत्युक्ते देवरानी। जानते नहीं जानते है शब्द बोलना ही नहीं है। देखिए तो पहले कितना इसमें सरल है। जब पहले ही सरेंडर कर देंगे तो कहाँ से आएगी भाषा। पूर्वं पठतु चिन्तयतु तदनन्तरम् अशुद्धम एव वस्ति तथापि वदतु उत्साहपूर्वकं न, एवं विश्वासः भवेत् यत् अहं सम्यक् वदामि। तर्हि एतेषां वाक्यानाम् एकवारं वयं वाचनं कुर्मः। एकः कोऽपि कुर्यात्, नवीनमपि वाक्यं वक्तुं शक्नुवन्ति। धनराज महोदय। शान्ता रामस्य स्वसा। स्वसा इत्युक्ते बहन। शान्ता रामस्य स्वसा अस्ति। अस्तु, अमित महोदय। सुभद्रा रुक्मण्याः ननन्दा। दीप महोदय। यमुना सूर्यस्य दुहिता। आम, शोभन। धनराज महोदय। सर एक बार और वापस बताओ। तत्र किं वक्तव्यमस्ति, यत्र ऋकारान्तशब्दाः सन्ति। एतेषां शब्दानां यथा दुहिता, माता, ननान्दा, याता, धातृत्यस्य धाता, एतासां सर्वासां वाक्यानि वक्तव्यानि सन्ति। यथा माता, याता, स्वसा, अत्र शान्ता स्थाने स्वसा अत्र भविष्यति। ननान्दा, दुहिता न, सर्वेपि ऋकारान्त शब्दाः सन्ति। नीलाक्षी महोदय भवती वदतु। मंदोदरी मयदानवस्य दुहिता आसीत् अथवा अस्ति, एवं किमपि अग्रे
अपि योजयितुं शक्नुमः। आवश्यकं नास्ति यत् यावत्पर्यन्तमस्ति भवन्तः द्वितीयस्तरस्य पठनं कुर्वन्ति अतः किञ्चित् इतोपि। हा, रञ्जना महोदय। सर माता बालकं ताडयति। माता बालकं ताडयति, शोभनं, नवीनं वाक्यम्, उत्तमम्। इकारान्त नपुंसकलिङ्गशब्दानां वाक्यप्रयोगः तत्र समीचीनप्रकारेण दृश्यते वा न? किञ्चित् मन्ये तथा तावत् सम्यक् नास्ति, तथापि दृश्यते न? तर्हि माता यथा अस्ति एव दधि, एते नपुंसकलिङ्गशब्दाः। दधि, वारि, अक्षि, अस्थि, शक्ति, शुचि। मन्यत्र दधि, अक्षि, वारि, शुचि इत्यादयः नपुंसकलिङ्गशब्दाः, ईदृशाः इकारान्ताः। तर्हि अमित महोदय वदतु वाक्यम्। प्रश्न है क्या ये जो सभी पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग जो शब्द है महोदय, उसका कोई लिस्ट मिल सकता है? अब ये इकारात्, उकारात्, ऋकारात् में यद् व्याकरणं पुस्तकं यदि भवतः पार्श्वे किमपि अस्ति तस्मिन् भवति न? अकारान्त शब्दानाम् अधः यथा बालक शब्दरूपस्य किमपि पुस्तकम् अस्ति। आम् महोदय। तर्हि तस्मिन् शब्दरूपे पश्यतु, अधः लिखितः भवति। इसी प्रकार से यदि तत्र रामस्य रूपं लिखितम् अस्ति अथवा बालकस्य, इसी प्रकार से राम, बालक, मोहन, श्याम इत्यादि रूपाणि चलिष्यन्ति। यथा सारे मिल जाएंगे। हाँ, यथा तत्र वारि मुख्य रूप नपुंसकीकारान्त मध्ये वारि इति रूपं मिलिष्यति। वारि, वारिणी, वारिणी। तर्हि अधः लिखितः भविष्यति। इसी प्रकार से दधि, अक्षि, अस्थि, शक्ति इत्यादि नपुंसकलिंग, इकारांत नपुंसकलिंग चलेंगे न? तर्हि भवन्तः तथा तत्र द्रष्टुं शक्नुवन्ति। इतोपि प्रायशः येषां वाक्यानां मुख्यरूपेण प्रयोगः भवति। अब अधुना अकारान्त पुल्लिंग, ईकारान्त स्त्रीलिंग, आकारान्त स्त्रीलिंग न, अथवा नपुंसकलिंग मूलरूपेण एतेषां मकारान्त हलन्त अस्ति चेत् वदनस्य आवश्यकता न भवति। भवन्तः तत्र दृष्ट्वा एव कर्तुं शक्नुवन्ति, ज्ञातुं शक्नुवन्ति। चलतु तर्हि अग्रे चलामः। अग्रे प्रवीण महोदय एकं वाक्यं वदतु भवान्। माता दधि मथनाति। माता दधि मथनाति। तत्र अत्र अस्ति द्वितीया विभक्तौ न? सर्वत्र यथा माता दधि इति अस्ति द्वितीया विभक्तौ, दधि को मथती है दही को, किंतु अत्र दधि यथा वारि, वारिणी, वारिणी, वारि, वारिणी, वारिणी, फलं फले फलानि, फलं फले फलानि न? तो नाम नपुंसकलिंगस्य प्रथमा विभक्तौ द्वितीया विभक्तौ च समानमेव रूपाणि चलन्ति। प्रथमा विभक्ति और द्वितीया विभक्ति में समान ही रूप चलते हैं, इसलिए दोनों में समान ही रूप चलेगा। अतः प्रथमा विभक्ति में भी दधि और द्वितीया विभक्ति में भी दधि ही। अतः अत्र माता दधि मथनाति। अग्रे अस्ति वारि पतति। एतत्तु अस्ति प्रथमा विभक्तेः एव। अन्यः रञ्जना महोदय वदतु। मातुः अक्षि कष्टं भवति। तत्र अक्षि इति न, तदा अक्षि इति सप्तमी एवं वाक्यं भवति वदति चेत् अक्षि इति न भविष्यति न? यतोहि तत्र स्पष्ट। पुनः वाक्यं वदतु। अक्षि कष्टं भवति। माता की आंख में कष्ट। तर्हि अक्षि कथं भविष्यति? आंख में। माता की के आंख में कष्ट हो रहा है
तत्र सप्तमी विभक्तिः अक्षि मध्ये न तर्हि तत्र अक्षि इत्यस्य सप्तमी विभक्तेः रूपं चलिष्यति न अष्ट न किन्तु अत्र अत्र वाक्यम् अस्ति नाम प्रथमा विभक्तेः अथवा द्वितीया विभक्ति मूलरूपेण अन्यथा समस्या भविष्यति अहमेतदर्थं वदामि अन्यथा समस्या नास्ति तत्र यदि कर्तुम् इच्छति चेत् मातुः अक्षि इत्यस्य अक्षणः अक्ष्णि मातुः अक्ष्णि अस्तु तर्हि एवं प्रकारेण भवती कर्तुं शक्नोति अक्षि अक्षिणी अक्षीणि वारि वारिणि वारीणि दधि दधिनी दधीनि न अस्तु अन्य धन्यवादः। अन्यः धनराज महोदय हरिणस्य अक्षि रमणीयम् हरिणस्य अक्षिः रमणीयम् आम् शोभनम् उत्तमम् नीरज महोदय जी सर। गंगा शुचिः अस्ति। शुचि इत्युक्ते जानन्ति किं भवति शुद्ध स्वच्छ हाँ शुद्ध स्वच्छ पवित्र पवित्र। नीलाक्षी महोदय भवती एकं वाक्यं वदतु बालकस्य अस्ति भग्नं जातम् बालकस्य अस्ति भग्नं जातम् अस्तु शोभनम् अर्चना महोदय दुर्योधनस्य शक्ति भग्नम् अभवत्। अस्तु इदानीं हलन्तशब्दानां वयं रूपाणि पश्यामः हलन्ताः नपुंसकलिङ्गशब्दाः हलन्त इत्युक्ते हल येषामन्ते हल इत्युक्ते व्यञ्जनानि व्यञ्जनानि युक्तानि व्यञ्जनयुक्ताः शब्दाः यथा जगत् अकारान्त कर्मन् नकारान्त पयस् सकारान्त मनस् सकारान्त हविष् षकारान्त यस् यशस् सकारान्त धनुष् चक्षुष् व्योमन् नामन् चर्मन् इतोपि भगवत् विद्वस् इत्यादयः शब्दाः सन्ति हलन्ताः नपुंसकलिङ्गशब्दाः एतत्तु एवं प्रकारेण यदि हलन्त स्त्रीलिङ्गशब्दाः पश्यामः चेत् यथा उपनिषद् इतोपि संसद् इत्यादयः अग्रे वयं पठिष्यामः तेषां तर्हि प्रातिपदिकम् अस्ति प्रातिपदिकम् इत्युक्ते मूलम् तर्हि जगत् जगति जगन्ति कर्मन् इत्यस्य वदतु नीरज महोदय सर। जगत् जगति जगन्ति कर्म कर्मणि कर्माणि। आगे पढ़े सर। न पर्याप्तम् एकम् एव सर्वे वदन्तु आयुष द्विवेदी जी महोदय पयः पयसि पयांसि पयस् इति किं भवति जानाति एस् लक्ष्मी महोदय भवती वदतु वक्तुम् इच्छति अर्थं न जानामि पयस्। पयः पयः इत्युक्ते किं नीलाक्षी महोदय भवती जानाति दूध दूध आम् दुग्धं पयः इत्युक्ते दुग्धं यशस् यशः यशसि यशांसि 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 यशः यशसि यशांसि यशांसि।
अग्रे वदिष्यति प्रवीण महोदय। नाम नामनि नामानि तर्हि एवं चिन्तयन्तु, बहवः वदन्ति यत् नामः मम नामः, अत्र पश्यन्तु, अत्र नामः नास्ति, केवलं नाम। हिंदी की तरीके से दिख रहा है किंतु है वही, इसमें विसर्ग नहीं रहेगा। मम नाम, मम नाम यत्किमपि अस्ति ना, अथवा नामानि, बहुत से नाम है तो नामानि। अब इसमें नानी नहीं जोड़ेंगे आप, मानी ना, नामानि ह्रस्व इकारान्तः अस्ति। धनुः धनुषी धनूंषि, मनः मनसि मनांसि, मनः एव मनुष्याणां कारणं बन्धमोक्षयोः। तु प्रथम अग्रे पश्यामः वयं सर्वनामवाचकानि विशेषणानि। विशेष्यस्य यल्लिङ्गं तदेव विशेषणस्यपि भवति। तत्र एकं सूत्रम् अस्ति, यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। इत्युक्ते लिङ्गं विभक्तिः वचनं सर्वमपि समानं भवति। यत् विशेष्यस्य भवति तथैव विशेषणस्य। विशेष्यस्य यत् वचनं तदेव वचनं विशेषणस्यपि भवति। यथा बालकः अस्ति। सर्वप्रथमं वयं सर्वनाम विशेषणं पठिष्यामः। सर्वनाम विशेषण, बालकः अस्ति तर्हि सः बालकः अस्ति, न दूरे अस्ति चेत् सः, समीपे अस्ति तदा एषः। भवान् बालकं जानाति, भवान् बालकं जानाति, तर्हि भवान् तं बालकं, यतोहि यत्र द्वितीया विभक्तेः एकवचनम् अस्ति। बालकं जानाति, भवान् तं बालकं जानाति। यदि तत्र भविष्यति भवान् बालकान् जानाति, तर्हि किं भविष्यति? हस्तमुत्थापयेत् यः वक्तुम् इच्छति, यः जानाति। तत्र लिखितम् अस्ति भवान्, नीलाक्षी जी वदतु। भवान् तं बालकान् जानाति। अस्तु, शोभनम्, उत्तमं। भवान् तान् बालकान् जानाति। भवान् बालकेन सह क्रीडति। अर्चना महोदय। तेन बालकेन सह क्रीडति। आम्, शोभनं। भवान् तेन बालकेन सह क्रीडति। भवान् बालकाय पुस्तकं ददाति। चतुर्थी विभक्तिः अभवत्, तर्हि भविष्यति किम्? एस् लक्ष्मी महोदय। पुस्तकं ददाति। किम्? भवान् तेन बालकाय पुस्तकं ददाति। बालकाय, तेन तु उपरि अभवत् महोदय। तस्मै अत्र आटोमेटिक् अस्ति, एतदर्थम् आगतम्। तत् चिन्तनं तथैव भवेत्, न किञ्चित् विचिन्त्य आगच्छेत्, तदा सम्यक् भवति। भवतु। तस्मै बालकाय। चतुर्थी विभक्ति एकवचने भवति तस्मै, स्त्रीलिङ्गे तस्यै। भवान् बालकात् लेखनीं स्वीकरोति। किं भविष्यति आयुष जी? तस्मात् बालकात् लेखनीं स्वीकरोति। तस्मात् बालकात् लेखनीं स्वीकरोति। शोभनम्। भवान् बालकस्य नाम जानाति इति वाक्यं वदिष्यति। इदानीं दीप महोदय। भवान् तस्य बालकस्य नाम जानाति। भवान् तस्य बालकस्य नाम जानाति। शोभनम्। भवान् बालके विश्वसिति। अमित महोदय। क्षमा महोदय, अहं न जानामि। ब्रह्मपाल महोदय। तस्मिन् आएगा महोदय इसमें। आम, भवान् तस्मिन्, यतोहि सप्तमी विभक्ति एक वचने। अस्तु।
यदि तत्र अस्ति भवान् बालकेषु विश्वसिति, तत्र किं भविष्यति? तेषु बालकेषु। भवान् तेषु बालकेषु, सम्यक् उक्तवान् भवान्। यदि तत्र बहुवचने अस्ति बालकेषु तदा भविष्यति तेषु बालकेषु, उत्तमम्। एकवचने तदा तस्मिन्। एवमेव यदि स्त्रीलिङ्गे भवति चेत् तस्मिन् स्थाने तस्याम् इति भविष्यति। वयं तत् अग्रे पश्यामः। बालिका अस्ति, तर्हि बालिका इत्यस्य सर्वनाम विशेषणं भविष्यति सा। सा बालिका अस्ति। सः बालिकां जानाति। तर्हि किं भविष्यति रञ्जना महोदय? एकं तु बहु शीघ्रम् एतद् आगच्छति। ऑटोमेटिक अस्ति, किमपि कृतम् अस्ति या स्वयमेव आगच्छति? अहं न करोमि तथापि भवतु। सः बालिकया सह क्रीडति। रञ्जना महोदय वदतु। सः तया बालिकया सह क्रीडति। आम्, शोभनं। सः बालिकायै अग्रे वदिष्यति। आयुष जी सज्जतां करोतु। सः बालिकायै पुस्तकं ददाति। अहं न जानामि महोदय। न जानाति? अस्तु। अर्चना महोदय। सः तस्यै बालिकायै पुस्तकं ददाति। तस्यै स्त्रीलिंगे भवति तस्यै। तस्यै बालिकायै, पुल्लिंगे तस्मै, स्त्रीलिंगे तस्यै। अब यही से समझ लेंगे चतुर्थी विभक्ति स्त्रीलिंग में लगता है, इसलिए यहाँ पर तस्यै स्त्रीलिंग में लगेगा। तस्मै बालकाय। सः बालिकायाः लेखनीं स्वीकरोति। धनराज महोदय। नहीं पता। एतावत् सरलम् अस्ति। एकं तु अहम् प्रभवं स्वयमेव यदा गच्छति तदा समस्या। सः बालिकायाः, अत्र अस्ति पंचमी विभक्तिः। पंचमी विभक्तौ षष्ठी विभक्तौ च समानमेव चलति रूपं न। तर्हि तस्याः तस्याः एकवचने तु समानमेव। सः तस्याः बालिकायाः लेखनीं स्वीकरोति। सः बालिकायाः नाम जानाति। तर्हि संध्या महोदय। संध्या महोदय अस्ति? भवतु। प्रवीण महोदय। सः तस्याः बालिकायाः नाम जानाति। अस्तु। नीरज महोदय वदिष्यति अग्रिमं वाक्यं। सः बालिकायां विश्वसिति। सा तस्मात् बालिकाया विश्वसिति। कः एतस्य वाक्यस्य शुद्धं रूपं वदिष्यति? अर्चना महोदय। सा तस्यां बालिकायां अत्र सप्तमी विभक्तौ भवति तस्यां। तस्यां सा तां तया तस्यै तस्याः तस्याः तस्यां। मित्रं तत् मित्रम् अस्ति। मित्रमिति स्त्रिया नाम नपुंसकलिंगे भवति। मित्रः भवति। अब ये कहिए कि मित्रम नपुंसकलिंग में कैसे, तो मित्रम नपुंसकलिंग में होता है, मित्रः करेंगे तो वह पुल्लिंग सूर्य का पर्यायवाची हो जाता है। इसलिए मित्र फ्रेंड बोलना है तो मित्रम ही रहेगा नपुंसकलिंगे। एतस्य सर्वनाम विशेषणम् अभवत् तत् मित्रम् अस्ति न। भवान् मित्रं स्मरति। इदानीं वदिष्यति सुशील महोदय। तु उत्तरमेव आगच्छति शीघ्रं स्वयमेव। न जाने किं कृतवन्तः इति। भवान् मित्रेण सह क्रीडाङ्गणं गच्छति।
तेन तेन भवान् मित्राय शीघ्रं शीघ्रं वदतु, अत्र तु स्वयमेव आगच्छति अन्यथा उत्तरं। भवान् मित्राय धनं ददाति, किं भविष्यति? सर्वेपि वक्तुं शक्नुवन्ति। भगवान तस्यै मित्राय धनं ददाति। तस्मै, तस्यै न, भवान् मित्रात् फलं स्वीकरोति। भवान् तस्मात् मित्रात् फलं स्वीकरोति। आम्, यतोहि तत्र नपुंसकलिङ्गे प्रथमा विभक्तौ द्वितीया विभक्तौ च रूपं समानमेव तथा च भिन्नं चलति, तथानुगुणम् अनन्तरं तृतीयातः आरभ्य पुल्लिङ्गवदेव चलति। यथा तस्य अतः भवान् मित्रस्य नाम जानाति, किं भविष्यति? तस्य तस्य मित्रस्य नाम जानाति। भवान् मित्रे विस्निह्यति। तस्मिन् तस्मिन्, आम्, शोभनम्। अब इदानीं वयम् एकं श्लोकं पठामः, कथम् एतस्य उच्चारणं करणीयम् इति वयम् इत्यपि जानीमः। अहं वदामि। वदामि, अनन्तरं वदतु भवान् अपि, चिन्ता मास्तु। काव्यशास्त्रविनोदेन, वदन्तु सर्वेपि। कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणाम्। प्रवीण महोदय, एक निमेष, कोऽपि एकः एव वदेत्। तत्र तथैव कलहेन यथा ध्वनिः आगच्छति तथैव अत्रापि आगच्छति। कोऽपि एकः एव वदेत्, न हस्तमुत्थापयतु, कः वक्तुम् इच्छति? अहं वदामि। अमित जोशी, पूर्वम् अहं वदामि, अनन्तरं भवन्तः वदन्तु, नाम येन त्रुटिः न भवेत्। काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणाम् निद्रया कलहेन वा। अब इदानीं संध्या महोदय वदिष्यति, यथा वयम् एकां पूर्णां पङ्क्तिं वदामः, यथा काव्यशास्त्रविनोदेन कालो गच्छति धीमताम्। काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। अब इदानीं नीलाक्षी महोदया वदिष्यति, यथा एक पूर्णं श्लोकं, यथा काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। वदतु। काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। एतेषाम् इदानीम् अर्थं जानीमः। काव्यशास्त्रविनोदेन, काव्यशास्त्रविनोदः इत्युक्ते हासपरिहासः न भवति, इत्युक्ते काव्यशास्त्राणाम् अध्ययनेन कालः समयः, काव्यशास्त्राणाम् अध्ययनेन समयः धीमताम् इत्युक्ते विदुषां विद्वज्जनानां सज्जनानां कालः गच्छति। धीमतां काव्यशास्त्रविनोदेन कालः गच्छति। बुद्धिमतां बुद्धिमन्तः ये जनाः भवन्ति तेषां समयः, काव्यशास्त्राणाम् इत्युक्ते केवलं पोयटिक्स् इति न, शास्त्र इत्युक्ते कमपि काव्यम् अथवा शास्त्रम्, एतेषां काव्यानां शास्त्राणां विनोदेन नाम अध्ययनेन कालः गच्छति। किन्तु मूर्खाणां समयः कथं गच्छति? मूर्खाणां तु कालः
व्यसनेन निद्रा कलहेन वा। ये मूर्खाः भवन्ति तेषां कालः व्यसनेन दुर्व्यसनेन न तदनन्तरं निद्रया अथवा ते निद्रां कुर्वन्ति निद्रया भवति कालः गच्छति अथवा कलहेन परस्परं कलहं कुर्वन्ति। अत्र मन्ये आगच्छति बुद्धिमतानां जनानां समयः अत्र बुद्धिमतामेव भवेत् मन्ये बुद्धिमतां जनानां समयः काव्यशास्त्रस्य अध्ययनस्य रसास्वादनेन व्यतीतं भवति किन्तु मूर्खाणां समयः व्यसनेन वा निद्रया वा कलहेन वा व्यर्थमेव गच्छति। मन्ये भवन्तः सर्वेपि अर्थम् अवगतवन्तः। तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। इतोपि कोऽपि प्रश्नः तु नास्ति कस्यापि कोऽपि प्रश्नः तु नास्ति कस्यापि।